अथ श्रीमद्भगवद्गीता द्वादशो अध्याय। अर्जुनोवाच अधुना त्वया यथा कथितं केचिद् निरन्तरं युक्तास्त्वां सगुणा साकारम् उपासते तथा केचित् तवाच्चरमव्यक्तं रूपं निर्गुण निराकारम् उपासते तेषां क उपासका अतीव श्रेष्ठा। श्रीभगवानुवाच ये मय्यासक्तमनसः परया श्रद्धया युक्त भक्ता निरन्तरं मामुपासते तानुपासकान् सर्वश्रेष्ठान् मन्ये। परन्तु ये तवाप्ये अव्यक्तरूपमुपासते तान् ये सर्वत्र समबुद्धय सम्पूर्णप्राणिहिते रता इन्द्रियसमूहं संयम सर्वत्र परिपूर्णमचिन्त्यं कुटस्थमचलं अनिर्देश्यं ध्रुवमक्षरम् अव्यक्तं च रूपमुपासते तेऽपि मामेव प्राप्नुवन्ति। भगवन् तदा तव भक्ति कुर्वन्त कथं श्रेष्ठा अभूवन्। ये अव्यक्तासक्तमनसो मानवा अव्यक्तस्वरूपमुपासते तेषां कृते साधने कष्टमधिकं भवति यतो देहाभिमानो अव्यक्तम् अति काठिन्येन प्राप्नुवन्ति। परन्तु ये सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्यभावेन मां ध्यायन्तम् उपासते ये पार्थः तेषां मय्यासक्तमनसां भक्तानामहं मृत्युसंसारसागरात् झिटीति समुद्धर्ता भवामि। हे भगवन् एतादृशो भक्तोऽहं कथं भवितुं शक्नुयाम्। त्वं मनो मय्यवादास्त्वं मय्येव बुद्धिं निवेशय मयि अर्पितमनो बुद्धिस्त्वमत ऊर्ध्वं मय्येव निवस्यसि नात्र संशय। इत्येवं मनोबुद्धि स्थिरकर्तुम् असमर्थं त्वं तदा हि धनञ्जय अभ्यासयोगेन मां प्राप्तुमिच्छ। यदि त्वमभ्यासयोगे असमर्थोऽसि तदा मत्कर्मपरायणो भव मदर्थमपि कर्माणि कुर्वाण सिद्धिमवाप्स्यसि मदर्थमपि कर्माणि कर्तुं त्वं समर्थोऽसि तदा त्वं मम भक्तियोगमाश्रित्य मनोबुद्धिवशीकुर्वन् सर्वकर्मफलत्यागं कुरु। भगवन्नेवं क्रमेण तु कर्मफलं त्यागश्चतुर्थं निकृष्टं साधनम् अभूत्। न हि भ्रातर्योगसमता रहिताभ्यासशास्त्रीयं ज्ञानं श्रेष्ठं योगरहिता शास्त्रीयज्ञानात् ध्यानं श्रेष्ठं योगरहितात् ध्यानात् कर्मफलं त्यागश्रेष्ठम्। एतस्त्यागान् चिरात् पारां शान्ति प्राप्नोति। भगवन्नुपर्युक्तानां चतुर्णां साधनानां मध्यं केनाप्यकेनं साधनेन त्वं प्राप्तस्य सिद्धिभक्तस्य कानि लक्षणानि भवत्यार्था तस्मिन् के गुणा भवन्ति। स कञ्चनापि प्राणिनां न देष्टि एतावदेव न हि तस्मिं सम्पूर्णप्राणिभिः सह मित्रता प्रेम सर्वेषु करुणा दयालुता च भवत्। सोऽहं ममत्वरहितः क्षमाशीलः सुखदुःखप्राप्तौ समप्राप्तपरिस्थितौ सन्तुष्टः स तिष्ठति स मय्यार्पितमनोबुद्धिः भवति।
शरीरमिन्द्रियाणि मनस्तस्मिं वशे सन्ति एवं सदृढनिश्चयी भक्तो मम प्रिय। अन्ये कस्तव प्रिय यस्मात् भक्तात् कश्चिद्विजते स्वयमपि च कस्मान् विजयते। एतादृशो हर्ष्या भयोद्वेगरहितो भक्तो मम प्रिय। भगवान् अन्यकं प्रियस्तव यात्मनः कृते कश्चित् वस्तुन आवश्यकतां न मन्यते। यो बाह्याभ्यन्तरशुचिर्दक्षो अर्थात् यदर्थं मनुष्य शरीरं प्राप्तं तत्कार्यं भगवत प्राप्ति येन कृतम्। यं संसारादुर परमते यस्य हृदये व्यथा नास्ति यं सुखोभोगार्थ क्रियमाणानां नूतनानां कर्माणां त्यागी एतादृशु स्वभक्तो मम प्रिय। अपरं कस्यचित्प्रिय यो न अनुकूलतायां प्राप्तायां हृष्यति न च प्रतिकूलतायां प्राप्तायां द्वेष्टि। यो न दुःखदायिनी परिस्थितिं प्राप्य शोचति न च सुखदायिनीं परिस्थितिमिच्छति। ये शुभाशुभ कर्मसु रागदेशो यो त्यागी अस्येत्येषादृश सभक्तो मम प्रिय। भगवन्नन्ये कस्यतो प्रिय ये शत्रु मित्रोयो मानापमानयो अनुकूल प्रतिकूलोयो सुख दुःखोयो च सम संसारासक्तिरहिताश्चास्ति यस्य निन्दा स्तुति समेस्त यो मननशीलो येन केन प्रकारेण शरीर निर्वाहे सन्तुष्टो निवासस्थाने शरीरेऽपि च ममत्वासक्तिरहित स्थिरबुद्धिश्चास्ति स भक्तिमान् नरो मे प्रिय। अधुना यावत् त्वया सिद्धभक्ता प्रतिभाजनानि प्रोक्ता सम्प्रति त्वमेव कथय तवातीव प्रियक। ये श्रद्धा प्रेमपूर्वकं मत्परायणा सत्योपयुक्तानि सिद्धभक्तानां लक्षणानि च रुचिपूर्वकं सेवन्ते तत् एवं विधा साधकभक्तां ममातीव प्रिया। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम 12 अध्याय। संस्कृत भाष्यं श्रीमद्भगवद्गीता 12 अध्याय परिपूर्णमस्तु। श्री परमात्मने नमो नमः।